హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ విజయ కిచెన్ అండ్ వ్లాగ్స్ అండి. నిన్నటి దినం మా స్కూల్లో సరస్వతి పూజ అయితే జరిగింది. దాని గురించిన కొన్ని వీడియోస్ మీ ముందుకైతే తీసుకొచ్చాను. ఒకసారి చూసేద్దామా. గణానాం త్వా గణపతిం మవామహే కవిం కవీనాముపమస్రావస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిస్తే దశాగణం. శ్రీమన్మహాగణాధిపతయే నమః. ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజనేపతి ధీనా పవిత్రయవసో महासरस्वत्यै नमः. गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरा. गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः. गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां श्री दक्षिणामूर्तये नमो नमः. तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदेतेङ्ग्रियुगं स्मरामि. यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीर्विजयोर्भूति ध्रुवादन्मम. अनन्या चिन्तयं दोमाये जनात्पर्युपाससे तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्. पवित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थायां संभवामि युगे युगे. लक्ष्मीनारायणाभ्यो नमः. उमामहेश्वराभ्यो नमः. वाणी हिरण्यगर्भाभ्यो नमः. शुचिपुरन्दराभ्यो नमः. श्री सीतारामाभ्यो नमः. पार्वती परमेश्वराभ्यो नमः. ग्रामदेवतायै नमः. कुलदेवतायै नमः. ग्रामदेवतायै नमः. कुलदेवतायै नमः. मातृभ्यो नमः. पितृभ्यो नमः. आचार्यादि सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमः. ममोवाता दुर्दक्षयद्धारा श्री परमेश्वर परमेश्वरी प्रीत्यर्थम शुभाभ्याम शुभेशो परमुहूर्ते महाविष्णुराज्ञाय प्रवर्तमानस्य अद्य ब्रह्मणा द्वितीय परार्ते श्री श्वेतवराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथम पादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः रक्षादिग्भागे श्रीशैलस्य नैऋते प्रदेशे कृष्णाकावेर्योः मध्यमप्रदेशे गोदावर्याः दक्षिणे तीरे शालिवाहनशको बौद्धावतारे रामक्षेत्रे अस्मिन् वर्तमानेन व्यावहारिकचान्द्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये स्वस्थश्री क्रोधी नाम संवत्सरे उत्तरायणे शिशिर ऋतौ महिषमानस्य पूर्वोत्थरन्तु देवा द्वादशम्यां शुभतिथौ वासरा शुभवासरयुक्तानां शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्माकमस्तं तु देवाः सर्वेषाम् इदं ब्रह्मवक्षसे ममोपात्ताः अस्य श्री देवदेवोत्तमस्य देवतात् सार्वभौमस्य यजमानस्य यजमानयोः अस्य श्री लावणूर् उन्नत पाठशाला महोत्सव शुभमुहूर्त समये यजमानस्य सर्वेषां सकल विद्यार्थी विद्यार्थीनां यजमानस्य सकल प्रधानोपाध्याय अध्यापकाय
उपाध्यायां विद्यार्थिनीनां सर्वेषां सकलां मनोवाञ्छाभीष्टकामनाफलसिद्ध्यर्थं सर्वेषां नानागोत्रोद्भवस्य नानावंशोद्भवस्य क्षेम स्थैर्यं धैर्यं विजयं अभयं आयुः आरोग्यं ऐश्वर्याभिवृद्धिसहायेन सिद्ध्यर्थं धर्मार्थकाम्यमोक्षचतुर्विधान् फलपुरुषार्थसिद्ध्यर्थं इष्टकाम्यार्थं मनोवाञ्छाफलसिद्ध्यर्थं सर्वेषां वाचकान् मानसिकान् सांसर्गिकपीडादोषनिवारणासिद्ध्यर्थं सर्वेषां सकलविद्यार्थीनां सकल मनोवाञ्छान् अभीष्टयोग्यतानुग्रहप्राप्तिसिद्ध्यर्थं सकल उत्तीर्णतानुग्रहशान्तिसिद्ध्यर्थं निर्विघ्नेन परिसमाप्तिदेवता प्रीत्यर्थे महागणपति सहित्यादि महालक्ष्मी सहित सरस्वती पूजनं च करिष्ये इति संकल्प्य